नमे नमः। गन्धपुष्पं नमः। अभीष्ट सिद्धि मे देव शरणागत तारक भक्त्या समर्पयेतुभ्य तृतीया वर्णार्चन पृथ्वेन्द्राय नमः। गन्धपुष्पं नमः। गन्धपुष्पं नमः। गन्धपुष्पाय नमः। वरुणाय नमः। गन्धपुष्पाय नमः। कुबेराय नमः। गन्धपुष्पसनाय नमः। गन्धपुष्पब्रह्मणे नमः। गन्धपुष्पनमाय नमः। गन्धपुष्पमयादीप्राय संसारे शरणवा शरणागत भगत्या समर्पयेतुभ्य चतुर्थ्यावरणाचरण पञ्चम्यावरणे पुष्पादिभूमन्त्राय नमः। शक्रये नमः। धर्मणाय नमः। खड्गाय नमः। अंकुशाय नमः। पाशाय नमः। पदाय नमः। त्रिशूलाय नमः। सूर्याय नमः। चक्राय नमः। देव्या।